अरणिष्ठम यथा ज्योति, अरणिष्ठम यथा यथा ज्योति, प्रकाशांतर कारणम, प्रकाशांतर प्रकाशांतर कारणम, कारणम, तद्वत् शब्दो विबुद्धिस्थ, तद्वत् शब्दोऽपि बुद्धिस्थ, श्रुतीनां कारणं पृथक्। श्रुतीनां कारणं पृथक्। इदानीम् अग्रिमकारिका वितर्कितपुरा बुद्ध्या, वितर्कितपुरा क्वचिदर्थे निवेशिता, क्वचिदर्थे निवेशिता, कारणेभ्यो विवृत्तेन, कारणेभ्यो विवृत्तेन, ध्वनिना सोनुगृह्यते, ध्वनिना सोनुगृह्यते। पुनरेकवारम्। वितर्कितपुरा बुद्ध्या, वितर्कितपुरा बुद्ध्या, क्वचिदर्थे निवेशितः, क्वचिदर्थे निवेशितः, कारणेभ्यो विवृत्तेन, ध्वनिना सोऽनुगृह्यते, एवमस्ति। वितर्कितः पुरा बुद्ध्या क्वचित् अर्थे निवेशितः कारणेभ्यः विवृत्तेन ध्वनिना सह अनुगृह्यते इति अस्ति। वितर्कितः पुरा बुद्ध्या क्वचित् अर्थे निवेशितः कारणेभ्यः विवृत्तेन ध्वनिना सह अनुगृह्यते इति तत्र पदच्छेदः। अन्वयप्रकारः पुरा, पुरा इत्युक्ते उच्चारणात् पूर्वम् इत्यर्थः। पुरा इत्युक्ते उच्चारणात् प्राक्। कोऽपि वा भवतु वक्ता प्रयोक्ता उच्चारणकालात् पूर्वम्, उच्चारणात् प्राक्। पुरा वितर्कितः, वितर्कितः इति उक्तम्। बुद्ध्या वितर्कितः भवति। वितर्कितः इत्युक्ते तर्केण निश्चित्य। तत्र अहं पश्यामि पुरा अनन्तरं वितर्कितः एतयोः द्वयोः मध्ये किञ्चित् अस्माभिः योजनीयं भवति अर्थपूर्णतायै। पुरा उच्चार्यमाणाः उद्दिष्ट अर्थप्रत्यायको वा इति वितर्कितः, ब्राकेट् मध्ये स्थापयतु। किमस्ति उच्चार्यमाणाः शब्दाः उद्दिष्ट अर्थप्रत्यायको वा इति, एतद् लेखनीयं भवता। एतद् पुरा अनन्तरं वितर्कितः एतयोः द्वयोः पदयोः मध्ये स्थापयतु, तदा अर्थावगमनाय सरलता भवति। ब्राकेट् मध्ये स्थापयतु, श्लोके नास्ति। किम् अभवत् इदानीम्? इदानीं कथं भवति? इदानीं कथं भवति तद्? पुरा उच्चारणात् प्राक् उच्चार्यमाणाः शब्दाः किं चिन्तयति यः प्रयोक्ता? प्रथमं किं चिन्तयति? उच्चार्यमाणाः शब्दाः उद्दिष्ट अर्थप्रत्यायकः वा, अर्थात् यदहम् अर्थं वक्तुं बोधयितुमिच्छामि तस्य प्रत्यायकः वा, बोधकः वा। प्रत्यायकः इत्युक्ते बोधकः इत्यर्थः। प्रयोक्ता प्रथमं चिन्तयति खलु, अहम् इदानीं यत्किमपि शब्दस्य उच्चारणं करोमि, ते शब्दाः मम मनसि यः अर्थः अस्ति तस्य प्रत्यायकाः वा इति किं करोति? वितर्कितः भवति। प्रथमं सः किं करोति? वितर्कितः। वितर्कितः इत्युक्ते तर्केण निश्चित्य।
विशिष्टेन तर्केण विशिष्टेन तर्किदः भवति अर्थात विशिष्टेन अन्यव्यावृत्तेन रूपेण विषयीकृतः अर्थात सः तत्पूर्ण रूपेण विषयीकृतः भवति अर्थात एवं यः शब्दः मया उच्चार्यते सः एतम् अर्थं बोधयेत् इति सः स्वमनसि निर्णयं करोति तदनन्तरम् एतत् सर्वं प्रोसेस् कर्तुं बहु समयः नावश्यकः एतत् सर्वं क्षणकाले भवति मनसि एतत् सर्वं क्षणकाले भवति न इदानीं श्वः मया किं किं वक्तव्यम् इति अहम् अद्य उपविश्य निर्णयं न करोमि तत्समये भवति सर्वं तत्सर्वं बहु ईजि प्रोसेस् अस्ति कारणम् अभ्यासबलेन यदा भवन्तः इदानीं नवीनभाषां पठन्ति इति चिन्तयतु तत्र भवताम् एकैक अर्थस्य प्रयोगाय एकैकस्य शब्दस्य विचिन्तनं करणीयं भवति मातृभाषायां तस्य आवश्यकता नास्ति मातृभाषायां भवन्तः धाराप्रवाहेण वदन्ति तर्हि भेदः कः अभ्यासः अभ्यासभेदः अभ्यासभेदेन भवति कदाचित् अन्यथा क्षणमात्रम् एतत् सर्वं टपटपटपटप इति मुखतः आयाति तर्हि तस्य कृते वितर्कः इत्युक्ते सः बहु वितर्कादिकं कृत्वा न उपविशति तद् स्वयमेव भवति परन्तु वक्तव्यमेवं भवति इति आशयः तर्हि तत्र वितर्कितः सः किं करोति तत्र वितर्कितः सः क्वचित् अर्थे निवेशितः सन् अर्थात् तर्कं कृत्वा क्वचित् अर्थे निवेशितः सन् अर्थात् एकस्य विशिष्टस्य अर्थस्य बोधनार्थं निश्चित्य इति अर्थः अर्थनिवेशितः तत् तादात्म्यापन्नः भवति सः अर्थात् स्फोटरूपः शब्दः स शब्दः किं भवति कस्मिंश्चित् अर्थे निवेशितः किं करोति करणेभ्यः इत्युक्ते कण्ठताल्वादिकरणेभ्यः विवृत्तेन इत्युक्ते कण्ठताल्वादिस्पर्शेन आघातेन किं भवति विवृत्तेन इत्युक्ते श्रवणयोग्यतां प्राप्य ध्वनिना सह नादेन सह ध्वनि इत्युक्ते अत्र नादः यदा वयं वदामः तत्र यः नादः उत्पद्यते सः नादः नादेन सह किं भवति श्रोतुः श्रोत्रेन्द्रियस्य विषयः भवति श्रोत्रेन्द्रियस्य विषयः भवति तर्हि सः किं करोति इति उक्तं प्रथमम् उच्चारणात् प्राक् मम मनसि यः उद्दिष्टः अर्थः अस्ति तस्य अर्थस्य एषः शब्दः प्रत्यायकः भवति वा इति चिन्तयित्वा सः किं करोति तस्य अर्थस्य बोधनाय एकस्य तत्र ध्वनेः तत्र अर्थे आरोपं करोति तद् आरोपं कृत्वा सः कण्ठताल्वादि अभिघातेन स शब्दः श्रवणगोचरः भवति नादेन सः शब्दः श्रोतुः कर्णपुटपर्यन्तं गच्छति श्रोत्रेन्द्रियपर्यन्तं गच्छति इति प्रोसेस् भवति इति प्रक्रिया तत्र तर्हि एतस्य आधारः कः तत्र एवमस्ति एकैकः अपि उच्चारणात् पूर्वम् एकस्य अर्थस्य संवेदनं कर्तुम् इच्छति एकैकस्य शब्दस्यापि एकैकः नियतः अर्थः अस्ति तदस्माभिः प्रथमं चिन्तनीयम् एकैकस्यापि शब्दस्य कश्चन नियतः अर्थः अस्ति
एकैकस्य अर्थस्य कृतेपि कश्चन नियतः शब्दः अस्ति तद्भवतः जानतु बेसिक तत्त्वमेतदस्ति एकैकस्य शब्दस्य कश्चन नियतः अर्थः अस्ति एकैकस्य अर्थस्य कृते कश्चन नियतः शब्दः अपि अस्ति अर्थः शब्दोऽपि अस्ति नियतः अर्थोऽपि नियतः अस्ति पूर्वमेव निश्चितः अस्ति तथा नास्ति अद्य घटः इत्युच्यते घटः श्वः घटः इत्युच्यते पटः श्वः पटः इत्युच्यते घटः इति भेदः न भवति घटः इत्युक्ते सर्वदा घटः अस्ति तस्य शब्दः अपि घटः तस्य अर्थः अपि घटः एषः निश्चितः तेन एषा प्रक्रिया चलति यदि एषा प्रक्रिया नियता नास्ति चेत् न चलति एकैकदिनम् एकैकस्य शब्दस्य अर्थः भिन्नः भवति एकैकदिनम् अर्थस्य कृते भिन्नः शब्दः भवति तत्तु न चलति तथा प्रपञ्चः न चलति अग्रे तेन कारणेन एतत् स्पष्टम् अस्ति तत्र एकैकस्य शब्दस्य एकैकः अर्थः नियतः एकैकस्य अर्थस्य एकैकः शब्दः नियतः अस्ति एतत् ज्ञातम् तर्हि यः वदति यः उच्चारणं करोति सः अपरं बोधयितुं यम् अर्थं बोधयितुम् इच्छति तस्य अर्थस्य बोधः एतेन शब्देन भवति वा इति विचिन्त्य निश्चित्य शब्दस्य उच्चारणं करोति अपरस्य बुद्धौ तस्य शब्दस्य अयम् अर्थः इति अपरस्य बुद्धौ अपि अस्ति तेन कारणेन एषः अर्थबोधनिश्चयया शब्दमुच्चारयति श्रोता अर्थं श्रुत्वा शब्दं श्रुत्वा अर्थम् अवगच्छति एतद्वयोः अपि एक म्यूचुअल् अण्डर्स्टाण्डिङ्ग् भवति अन्यथा अवगन्तुं न शक्यते यदा उदाहरणम् अहं मलयाळभाषायाम् एकस्य शब्दस्य उच्चारणं करोमि चेत् भवन्तः तस्य अर्थम् अवगन्तुं न शक्नुवन्ति किमर्थम् अर्थम् अवगन्तुं न शक्नुवन्ति भवतां बुद्धौ एतस्य शब्दस्य एषः अर्थः इति निर्णयः नास्ति एतस्य शब्दस्य एषः अर्थः अस्ति इति यः जानाति सः तस्य अर्थम् अवगच्छति अन्यः अर्थम् अवगन्तुं न शक्नोति तर्हि बुद्धौ सूक्ष्मरूपेण शब्दः अर्थः तयोः सम्बन्धः एतत् पूर्वमेव किं भवति फीडिङ्ग् भवति यदा कम्प्यूटर् मध्ये प्रोग्रामिङ्ग् इव अस्माकं बुद्धौ एतत् सर्वं प्रोग्रामिङ्ग् कृतमस्ति तेन कारणेन अवगम्यते एतत् बहु सैण्टिफिक् अस्ति अन्यथा कथं वयम् अवगन्तुं शक्नुमः तस्य अवगमनस्य एकमेव कारणम् एतयोः द्वयोः शब्दार्थयोः काचित् नियतः सम्बन्धः पूर्वमेव निश्चितः अस्ति तेन कारणेन एतस्य अवगमनं भवति अन्यथा तु न भवति इत्युक्ते एकस्य विशिष्टस्य शब्दस्य विशिष्टस्य अर्थेन सह विशिष्टेन अर्थेन सह विशिष्टस्य अर्थस्य विशिष्टेन शब्देन सह सम्बन्धः निश्चितः अस्ति तेन कारणेन घट इत्युच्यते चेत् पट इति अर्थबोधः न भवति पट इत्युच्यते चेत् घटः इत्यपि अर्थबोधः न भवति तस्य कारणम् एतदस्ति एतत् पूर्वमेव निश्चितमस्ति एतदेव वयं शास्त्रे वदामः किम् अयम् अर्थः बोद्धव्यः इति ईश्वरेच्छा शक्तिः इत्युच्यते शक्तिः इत्युच्यते शक्तिः नाम किमस्ति पदपदार्थयोः सम्बन्धः शक्तिः शब्दार्थयोः सम्बन्धः शक्तिः अस्मात् शब्दात् अयम् अर्थः बोद्धव्यः एतत् अनादिकालतः चलति ईश्वरेच्छा अस्ति
सः संकेतः अस्ति यत संकेतः अस्ति संकेतः नाम एकेन प्रकारेण एतदेकं अर्थावबोधाय एक टेक्निक अस्ति व्याकरणाः एतस्य संकेतं संकेतः इति कथयन्ति ज्ञातं विषय ज्ञातवन्तः वा भवन्तः तर्हि इदानीं वयं एतस्यैव अपरम् एकं विषयमपि पश्यामः शब्दः बुद्धिस्थः इति उक्तं पूर्वं बुद्धौ शब्दः क्रमरहितः भवति बुद्धौ शब्दः क्रमरहितः भवति अहं पूर्वमेव उक्तवान् शब्दः अक्रमः भवति कारणं वयं यदा पुस्तके लिखित्वा स्थापयामः इव अस्माकं बुद्धौ वाक्यानि लिखित्वा न स्थापितानि सन्ति विषयः अस्ति समयानुसारं तद्वाक्यरूपेण बहिरायाति इत्युक्ते शब्दः बुद्धौ क्रमरहितः अस्ति यः एषः क्रमरहितः शब्दः अन्यस्य कस्यापि श्रोत्रेन्द्रियस्य किं भवति विषयः न भवति राइट कारण भवतामन्तः क्रमरहितः शब्दः अस्ति सः तु अपरस्य श्रोत्रस्य कृते विषयः न भवति एषः बुद्धिस्थः शब्दः यदा विवृत्तः भवति यदा अभिव्यक्तः भवति विवृत्तः भवति तदा कथं भवति विवृत्तः भवति यत् कण्ठताल्वादि अभिघातेन किं भवति ध्वनितं भवति तत् मनसि यः अक्रमरूपेण शब्दः तत् कण्ठताल्वादिरूपेण ध्वनितं भवति ध्वनितं यदा भवति अपरः श्रवणेन्द्रियेण गृहीत्वा तस्य अर्थबोधस्य एतत् भवति इत्यर्थः एवं तस्य एवमस्ति यदा उदाहरणाय पश्यतु एतस्य रोल् कियदस्ति इति वदामि अन्धकारः अन्धकारे घटः अस्ति अन्धकारे घटं द्रष्टुं न शक्नोति तत्र एकं प्रकाशम् आनयति तर्हि घटः दृश्यते तर्हि प्रकाशः घटरूपेण परिवर्तितः वा नास्ति प्रकाशः घटदर्शनाय कारणं भवति तत् केवलं घटं किं करोति प्रकाशयति एवमेवम् उच्चारितः शब्दः अर्थं प्रकाशयति तर्हि शब्दस्य उच्चारितस्य ध्वनेः यदा घटदर्शनाय प्रकाशस्य रोल् कियदस्ति तावदेव रोल् अस्ति अन्यत् किमपि नास्ति तद् यदा न इदानीं पश्यतु प्रकाशः आगतः घटः दृष्टः तर्हि प्रकाशः घटः अस्ति इति वक्तुं शक्यते वा न एवमेवम् अर्थः भिन्नं भवतां मनसि अस्ति शब्दः अर्थं प्रकाशयति उच्चारितः शब्दः किं करोति अर्थं प्रकाशयति यथा अन्धकारे घटः अस्ति तं प्रकाशः कथं प्रकाशयति इव तत्र प्रकाशः घटः नास्ति तथापि प्रकाशः अस्ति चेदेव घटः दृश्यते प्रकाशेन विना घटः न दृश्यते इति भेदः इति तस्य विवरणम् अस्ति एतावद् तस्य एतस्याः कारिकायाः विवरणमस्ति पुनरेकवारं तत्र अन्वयं पश्यामः पुरा इत्युक्ते उच्चारणात् प्राक् उच्चार्यमाणाः उद्दिष्टार्थप्रत्यायको वा इति ब्राकेट् वितर्कितः क्वचित् अर्थे निवेशितः सन् सन् इति तत्र करणीयं सन् क्वचित् अर्थे निवेशितः सन् कर्णेभ्यः विवृत्तेन कर्णेभ्यः इत्युक्ते कण्ठताल्वादिकरणानि कर्णेभ्यः विवृत्तेन श्रवणयोग्यतां प्राप्तस्य ध्वनिना प्राप्तेन ध्वनिना सः अनुगृह्यते श्रोत्रेन्द्रियस्य विषयः भवति इति तस्य आशयः एतावत् पर्याप्तम्
वस्तुतः इतोपि तत्र कारिकात्रयं तत्र एतस्मिन् विषये अस्ति। तदनन्तरं पुनः इदानीं वाक्यपदीयस्य विषयः आरब्धः। इदानीं तत्र कारिकाचतुष्टयम् अभवत्। अस्तु, तर्हि वयम् अत्र इदानीं तिष्ठामः। इदानीम् अग्रिमवर्गः बुधवासरे वयं